नमो तस्सा भगवतो अरहतो सम्मा सम्बुद्दस्सा। नमो तस्सा भगवतो अरहतो सम्मा सम्बुद्दस्सा। नमो तस्सा भगवतो अरहतो सम्मा सम्बुद्दस्सा। एवं मे दुतं एकं समयं भगवा सावत्यं विहरति जेतवने अनाथपिण्डिकस्य आरामे। अतः भगवा पुब्बन्न समयं निवासित्वा पत्तचीवरमादाय सावत्यं पिण्डाय पाविषे। तेन कोपनसमयेन अग्गिकभारद्वाजस्य ब्राह्मणस्य निवेदने अग्गिप्रज्वलितो ते आहुति प्रज्वलिता। अतः भगवा सावत्यं सपदानं पिण्डाय चरमानो येन अग्गिकभारद्वाजस्य ब्राह्मणस्य निवेदनं तेनुपसंकमे। अदशाक अग्गिकभारद्वाजो ब्राह्मणो भगवन्तं दूरतः आगच्छन्तं दिश्वान भगवन्तं एतदवोच। तत्रैव मुण्डक तत्रैव समनक तत्रैव वसलक तिष्ठा इति। एवं वृत्ते भगवाग्गिकभारद्वाजं ब्राह्मणं एतदवोच। जानासि फन त्वं ब्राह्मण वसलं वा वसलकरणे वा दम्मेते। न क्वाहं भगवतं जानामि वसलं वा वसलकरणे वा दम्मे। साधु मे भवं गौतम तथा धम्मं देशेतु। यतहं चानेयं वसलं वा वसलकरणे वा धम्मेते। तेन हि ब्राह्मण सुनाये साधुकं मनसि करोये भाषिष्यामीते। एवं भौतिको अग्गिकभारद्वाजो ब्राह्मणो भगवतो पच्यस्वसि। भगवा एतदवोच। खोदनोपनायि च पापमाकीर्तय नरो विपन्नदिष्टिमायावे तञ्जन्यावसलो इति। एकजं वा द्विजं वापि यदपानानि हिंसते यस्य पाने दयानत्ति तञ्जन्यावसलो
තංජඤ්ඤාවසලෝයති යහන්ති පරිරුන්දතේ ගාමානි නිගමානිච නිග්ගාහකෝ සමඤ්ඤාත තංජඤ්ඤාවසලෝයති ගාමේවා යදිවාරඤ්ඤේ යං පරේසං මමයිතං තේයා අදින්නං ආදියතේ තංජඤ්ඤාවසලෝයති යහවේ ඉනමාදාය චුජ්ජමානෝ පලායතේ නහිතේ ඉනමත්තිතේ තංජඤ්ඤාවසලෝයති යෝවේ කිංචික්ක කම්යතා පන්තස්මින් වජතං ජනං හන්त्वा කිංචික්ක මාදේතේ තංජඤ්ඤාවසලෝයති යෝ අත්තහේතු පරහේතු ධනහේතු චයනර සාක්කි පුට්ටෝ මුසාභෘතේ තංජඤ්ඤාවසලෝයති යාඥාතේනං සකානං වා දාරේසු පතිදිස්සතේ සහසා සම්පීනවා තංජඤ්ඤාවසලෝයති යමාතරං වා පිතරං වා ජින්නකං ගතයොබ්බනං පවුසන්තෝන භරතේ තංජඤ්ඤාවසලෝයති යමාතරං වා පිතරං වා භාතරං භගිනින් සසුං හන්ති රාසේති වාචාය තංජඤ්ඤාවසලෝයති යමාතරං වා පිතරං වා භාතරං භගිනින් සසුං හන්ති රාසේති වාචාය තංජඤ්ඤාවසලෝයති යෝ අත්තං පුච්චිතෝ සන්තෝ අනත්තා මනුසාසතේ පටිච්චන්නේන මන්තේතේ තංජඤ්ඤාවසලෝයති යෝ කତ୍වා පාපකං කම්මං මාමං ජඤ්ඤාති චතේ යෝ පටිච්චන්න කම්මන්තෝ තංජඤ්ඤාවසලෝයති යෝ වේ පරකුලං ගන්්වා භුත්වාන සුවිභෝජනං ආගතං පටිපූජේතේ තංජඤ්ඤාවසලෝයති යෝ බ්‍රාහ්මණං වා සමනං වා අඤ්ඤං වාපි වනිබ්බකං මුසාවාදේන වංචේතේ තංජඤ්ඤාවසලෝයති යෝ බ්‍රාහ්මණං වා සමනං වා බත්ත කාලේ උපට්ඨ
पठिते रसेति वाचा न च देते तञ्जन्यावसलोयते असतं यद पब्रूते मोहेन पलिगुंठितो किंचिक्कं निजिगिंसानो तञ्जन्यावसलोयते योचत्तानं समुक्कंसे परञ्चमवजानते नैनो सेन मानेन तञ्जन्यावसलोयते रसका कदरियो च पापिचो मच्चरी सटो अहिरिको अनोत्तप्पी तञ्जन्यावसलोयते या बुद्धं परिभासते अथवा तस्य शावकं परिव्राजं घट्टं वा तञ्जन्यावसलोयते यो वे अनरासन्तो अरहं पठिजानते चोरो सब्रह्म के लोके एस को वसलादमो एते को वसलावुत्ता मया वो ये प्रकाशिता न जाचावसलोते न जाचाओति ब्राह्मणो कम्मनावसलोते कम्मनाति ब्राह्मणो तदमिनापि विजानाता यथा मेदं निदर्शनं चण्डालपुत्रो सोपाको मातंग इति विश्रुतो सोयसं परमं पत्तो मातंगयं सुदुर्लभं आगञ्जुं तस्सुपट्टानं खत्तिया ब्राह्मणा बहु यो देवयानमारुह्य विरजं सोमापतं कामरागं विराजित्वा ब्रह्मलोकोपगो ननं जाति निवारेसे ब्रह्मलोकोपत्तिया अध्यायक कुले जाता ब्राह्मणा मंत बंधुनो ते च पापेषु कर्मेषु अहिंसमुपदिश्यरे दिट्टेव धम्मे गारय्या संपराये च दुर्गतिं न ते जाति निवारेते दुर्गच्चा गरायवा न जाचा वसलोते न जाचाति ब्राह्मणो कम्मना वसलोते
खम्मनाति ब्राह्मणोते एवं बुद्धे अग्गिक भारद्वाजो ब्राह्मणो भगवन्तं एतदवोच अभिक्कन्तं भोगोतम अभिक्कन्तं भोगोतम शय्यतापे भोगोतम निकुज्जितं वा उकुज्जय्य पटिच्चन्नं वा विवरय्य मूलस्सवा मग्गं आचिक्केय अंधकारे वा तेलपज्योतं धारय्य चक्षुमन्तो रूपाणि दक्षिन्तेति एवमेवं भूता गौतमेन अनेक पर्यायेन धम्मोपकाशितो एषां भगवन्तं गौतमं शरणं गच्छामि धम्मं च भिक्खुसङ्घं च उपासकं मं भवं गौतमो धारयतु अजतज्ञे पाणुपेतं शरणं गतं ते एतेन सच्चवज्जेन सब्बदुःखं विनश्यतु एतेन सच्चवज्जेन सब्बभयो विनश्यतु एतेन सच्चवज्जेन सब्बरोगो विनश्यतु नमो तस्स भगवतो अरहतो सम्मा बुद्धस्स नमो तस्स भगवतो अरहतो सम्मा बुद्धस्स नमो तस्स भगवतो अरहतो सम्मा बुद्धस्स एवं मे दुतं एकं समयं भगवा सावत्यं विहरति जेतवने अनाथपिण्डिकस्य आरामे अतः भगवा पुब्बन्न समयं निवासित्वा पत्तचीवरमादाय सावत्यं पिण्डाय पाविषे तेन कोपनरमयेन अग्गिकभारद्वाजस्य ब्राह्मणस्य निवेदने अग्गिप्रज्वलितो ते आहुति प्रज्वलिता अतः भगवा सावत्यं सपदानं पिण्डाय चरमानो येन अग्गिकभारद्वाजस्य ब्राह्मणस्य निवेदनं तेनुपसङ्गमे अदशाक अग्गिकभारद्वाजो ब्राह्मणो भगवन्तं दूरतः आगच्छन्तं दिश्वान भगवन्तं
एतदवोच तत्रैव मुण्डक तत्रैव समनक तत्रैव वसलक तिट्टा इति एवं वृत्ते भगवाग्गिक भारद्वाजं ब्राह्मणं एतदवोच जानासि पन त्वं ब्राह्मण वसलं वा वसलकरणे वा धम्मेते न क्वाहं भगवतं जानामि वसलं वा वसलकरणे वा धम्मे साधु मे भवं गौतम तथा धम्मं देशेतु यताहं चानेयं वसलं वा वसलकरणे वा धम्मेते तेन हि ब्राह्मण सुनाये साधुकं मनसि करोये भासिष्यामीते एवं भौतिको अग्गिक भारद्वाजो ब्राह्मण भगवतो पच्चस्वसि भगवा एतदवोच खोदन उपनायि च पापमाकीचय नरो विपन्न दिट्ठिमायावे तञ्जन्यावसलो इति एकजं वा द्विजं वापि यदपानानि हिंसते यस्पाने दयानत्ति तञ्जन्यावसलो इति याहन्ति परिरुन्धते गामानि निगमानि च निग्गाहकसमं ज्ञात तञ्जन्यावसलो इति गामे वा यदि वारण्ये यं परेशं ममायितं तेया अदिन्नं आदियते तञ्जन्यावसलो इति याहवे इनमादाय चुज्यमानो पलायते नहि ते इनमत्तीते तञ्जन्यावसलो इति यो वे किञ्चिक्खम्यता पन्तस्मिन् वजतं जनं हन्त्वा किञ्चिक्कमादेते तञ्जन्यावसलो इति यो अत्तहेतु परहेतु धनहेतु च नरो साकिपुट्टो मुसाभृते तञ्जन्यावसलो इति याज्ञातेनं सकानं वा दारेषु प्रतिदिशते सहसा सम्पियेन वा तञ्जन्यावसलो इति यमातरं वा पितरं वा जिन्नकं गतयौवनं पौसन्तो न
भरते तञ्जन्यावसलोयते यो मातरं वा पितरं वा भातरं भगिनीं ससुं हन्ति रासेति वाचाय तञ्जन्यावसलोयते यो मातरं वा पितरं वा भातरं भगिनीं ससुं हन्ति रासेति वाचाय तञ्जन्यावसलोयते यो अत्तं पुच्चितो सन्तो अनात्ता मनुसासते पटिच्चन्नेन मन्तेते तञ्जन्यावसलोयते यो कृत्वा पापकं कर्मं मामं जन्याति च यो पटिच्चन्न कर्मन्तो तञ्जन्यावसलोयते यो वे परकुलं गत्वा भूत्वा न सुविभोजनम् आगतं न पटिपूजेते तञ्जन्यावसलोयते यो ब्राह्मणं वा समनं वा अन्यं वापि वनिभ्रकं मुसावादेन वञ्चेते तञ्जन्यावसलोयते यो ब्राह्मणं वा समनं वा बद्धकाले उपट्ठिते रासेति वाचा न च देते तञ्जन्यावसलोयते असतं यदपब्रूते मोहेन पलिगुण्ठितो किञ्चिक्कं निजिगींसानो तञ्जन्यावसलोयते यो चत्तानं समुक्कंसे परञ्चमवजानते नैनोसेन मानेन तञ्जन्यावसलोयते रासका कदर्यो च पापिच्चो मच्चरी सटो अहिरिको अनोत्तप्पी तञ्जन्यावसलोयते यो बुद्धं परिभासते अथवा तस्य शावकं परिव्राजं घट्टं वा तञ्जन्यावसलोयते यो वे अनरासन्तो अरहं पटिजानते चोरो सब्रह्म के लोके एस को वसलादमो एते को वसलावुत्ता मया वो ये प्रकाशिता न जच्चावसलोते
न जाचाओति ब्राह्मणो खम्मन वसलोते खम्मनाति ब्राह्मणो तदमिनापि विजानाता यथा मेदं निदर्शनं चण्डालपुत्रो सोपाको मातंग इति विश्रुतो सोयसं परमं पत्तो मातंगयं सुदुर्लभं आगञ्जुं तस्सु पट्टानं खत्तिया ब्राह्मणा बहु यो देवयान मारुह्य विरजं सोमापतं कामरागं विराजित्वा ब्रह्मलोकोपगो ननं जाति निवारेसे ब्रह्मलोकोपत्तिया अध्यायक कुले जाता ब्राह्मणा मंत बंधुनो ते च पापेषु कर्मेषु अहिंसमुपदिश्यरे दिट्टेव धम्मे गारय्या संपराये च दुर्गतिं न ते जाति निवारेते दुर्गच्चा गरायवा न जाचा वसलोते न जाचाति ब्राह्मणो खम्मना वसलोते खम्मनाति ब्राह्मणोते एवं बुद्धे अग्गिक भारद्वाजो ब्राह्मणो भगवन्तं एतदवोच अभिक्कन्तं भोगतम अभिक्कन्तं भोगतम शय्यतापे भोगतम निकुज्जितं वा उकुज्जय्य पटिच्चन्नं वा विवरय्य मूलस्सवा मग्गं आचिक्केय अंधकारे वा तेलपज्योतं धारय्य चक्षुमन्तो रूपाणि दक्षिन्तेति एवमेवं भूता गौतमेन अनेक पर्यायेन धम्मोपकाशितो एषां भगवन्तं गौतमं शरणं गच्छामि धम्मं च भिक्खु संघं च उपासकं मं भवं गौतमो धारयतु अजतज्ञे पाणुपेतं शरणं गतं ते एतेन सच्चवज्जेन सब्बदुःखं विनश्यतु एतेन सच्चवज्जेन सब्बभयो विनश्यतु
एतेन सच्च वाज्येन सब्ब रोगो विनाशतो